नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यस्य विश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। रामकृष्णसद्गुरूणा परमानुग्रहेण वेदार्थविबोधैषायाः पूरणार्थं सङ्कल्पितायां व्याख्यानमालायाम् आग्नेयसूक्तस्य अन्त्ये द्वे विषये अस्माभिः दृष्टव्ये। सर्वान् ज्येष्ठान् नत्वा अद्यतनं चिन्तनमारभे। राजन्तमध्वराणां गोपामुक्तस्य दीवीं वर्धमानं स्वेदने राजन्तम् अध्वराणाम् तः प्राक्तने मन्त्रे तत्त्वाग्ने द्विवेदी वेदोषावस्तर् धिया वयं नमो भरन्त एवासीचनेन नमो भरन्तः वयम् आगच्छाम नमस्कारं सम्पादयन्तः दोषावस्तः आगच्छाम। पुनः कं प्रति नमस्कारः तत्र विशेषणमुच्यते। राजन्त अध्वराणां राजन्तं राजदीप्तौ तस्मात् शत्रुप्रत्यये सति राजन्तं तृतीया एको राजन्तं दीप्यमानम् अध्वराणाम् अध्वर शब्दस्य हिंसारहितः इत्यर्थः यज्ञः। राक्षसकृत हिंसारहितानां यज्ञानां राजन्तं यज्ञानां दीप्यमानम् यज्ञसम्बन्धी या दीप्तिः तादृशदीप्त्या युक्तम् अध्वराणां राजन्तं गोपां गोपूरक्षणे इत्यस्मात् अच् प्रत्यये सति गोपा गोपा गोपूरक्षणे इति न। पारक्षणे इत्यस्मादेव गो गां भूमिं रक्षति इत्यतः गोपा गोपां रक्षकं ऋतस्य सत्यस्य अवश्यं भाविनः कर्मफलस्य जीविविं पौनः पुण्येन भृशं वा द्योतकम् द्विधातोः यङ्लुगन्तात् इ प्रत्ययः
अतः पुनः पुण्यार्थः कर्मफलद्योतकमृतस्य द्विदिवीं रक्षकम् अध्वराणां राजन्तम् आहुत्या आहुत्याधारम् अग्निं दृष्ट्वा शास्त्रप्रसिद्धं कर्मफलं स्मर्यते। यदा अग्निः दीप्यमानः अस्ति तस्मिन् अग्नौ या आहुतिः दीयते तस्याः साङ्गत्वं स्मरन्ति इत्युक्तः ऋतस्य दीदिविं सत्यस्य कर्मफलस्य द्योतकत्वं कथा दीप्यमानस्य अग्नेः अस्ति। स्वेदमे स्वेदमे स्वकीये गृहे यज्ञशालायां हविर्भिः वर्धमानं। दमशब्दस्य गृहमित्यर्थः। स्वकीये दमे यज्ञशालायां हविर्भिः वर्धमानं तादृशं राजानम् अज्राणां राजन्तं ऋतस्य दीदिविं स्वे दमे वर्धमानं गोपां वयं हविर्भरन्तः एमसि नमो भरन्तः एमसि प्रतिदिनम् इत्यर्थः। राजन्तं वर्धमानम् इत्यत्र उभयत्र पूर्वधातुस्वरः सृष्यते। राजदीप्तौ इत्यस्मात् शत्रुप्रत्ययः शत्रुप्रत्ययस्य पित्वा नन्दात्तत्वं ततः परं शत्रुप्रत्यये परतः शप्रत्ययः कर्तरिष्टमित्रेण शप्रत्ययस्य पित्वा नन्दात्तत्वं शपः परस्य शत्रुप्रत्ययस्य तास्यनुदात्ते नीदुपदेशात् पर रसार्वधातुकमनुदात्तमित्यनेन लसार्वधातुस्वरः तर्हि धातुस्वरः एव शिष्यते। राजन्तमिति रा इति उदात्तः धातुः ततः परस्य शप्रत्यय अवयवस्य स्वरितः ततः परस्य प्रत्ययस्वरः राजन्तमध्वराणाम् वर्धमानम् इत्यत्रापि वृद्धौ इत्यस्मात् शप्रत्ययः शप्रत्ययानन्तरं शानच् प्रत्ययः शपः पित्वा अनुदात्तत्वं धातुः उदात्तः शानचः अपि तास्यनुदात्तसूत्रेण धातोः स्वरः सृष्टिः तथा च वर्धमानम्। ईदीवीम् इत्यत्र अभ्यस्तानामादिः इत्यनेन आदिधातुस्वरः अध्वराणां राजन्तम् अध्वराणाम् इत्यत्र नैसुभ्याम् इति सूत्रेण अन्तोदात्तस्वरः अन्तोदात्तस्वरे सति ततः परस्य नाम प्रत्ययस्य सुत्वा ददातत्वम् अतः स्वरितस्वरः अध्वराणां गोपाम् इत्यस्य प्रातिपदिकस्वरेण अन्तोदात्तत्वम् कृतशब्दस्यापि प्रातिपदिकस्वरेण तकारोत्तरवर्ति अकारः उदात्तः ततः परस्य अस्य प्रत्ययस्य अनुदात्तस्य सुत्वात् अनुदात्तः स्वरिते कृते पुनः दीर्घविचित्र उदात्तः अस्ति इति हेतोः अनुदात्तं प्राप्तम्। स्वशब्दस्य अन्तोदात्तस्वरः तस्मात् सप्तम एकवचने इ प्रत्यये अनुदात्ते एकादेश उदात्तेन उदात्तः इत्यनेन स्थिते इति उदात्तः। दमशब्दस्तु वृषादित्वात् आद्युदात्तः वृषादित्वात् दमशब्दस्य आद्युदात्तस्वरः आद्युदात्तस्य सति दमे इति आद्युदात्तस्य अवशिष्टस्य शेषनिघातेन अनुदात्तस्वरः सुप्रत्ययस्य च अनुदात्तः इत्यतः तयोः उदात्तात्पर्यस्य सन्धौ कृतायां सन्धौ सति उदात्तात् उदात्तस्य स्वरितः इत्यनेन स्वरितस्वरः विद्यमानं स्वेदने सनः पितेव सूनवेग्ने सूतायनो भव स च स्वानः स्वस्तये। हे अग्ने
त्वं नः अस्माकम् अस्मदर्थं सूपायनः शोभनप्राप्तियुक्तः भव। तथा नः अस्माकं स्वस्तये विनाशराहित्यार्थं सचस्व समवेतो भव। अत्र उभयत्र दृष्टान्तः यथा सूनवे पुत्रार्थं पिता सुप्रापः प्रायेण समवेतो तद्वत्। पिता पुत्रं प्रति सुप्रापः एवं प्रायेण समवेतः सहैव भवति पिता रक्षति। यथा पुत्रं पिता रक्षति एवमेव त्वम् अस्मान् रक्ष। यथा पिता रक्षति उपायनं समीपगमनं शोभनम् उपायनं यस्य सः सूपायनः नाम पितृसमीपगमनं सुलभम् तथा अस्मत्समीपगः त्वं भूयाः अग्नि सुप्रापः भूयाः। हे अग्ने त्वं नः सूपायनो भव नः स्वस्तये सचस्व। सः नः तादृशः अग्नि तादृशो भवान् अग्ने पूर्वोक्तविशेषणयुक्तः सः विशेषणादिविशिष्टः यः अग्निः तादृशस्त्वम् अग्ने अस्माकं सूपायनो भव न स्वस्तये सचस्व। समवेतो भवति तत् अस्मच्छब्दादेशस्य न इत्येतस्य अनुदात्तं सर्वमित्यनेन अनुदात्तं सः इति तच्छब्दस्य प्रातिनिध्यस्वरेण उदात्तस्वरः अनुदात्तस्वरः नः इति अनुदात्तं सर्वम् उपादादौ इत्यधिकारे अयम् आदेशः विहितः इत्यतः सर्वोऽपि आदेशः अनुदात्तः। पितेव चादयो अनुदात्ताः इति इव शब्दे अनुदात्तः निपाताः आदिदात्ताः चादयस्तु अनुदात्ताः इत्यनेन इव शब्दः इव शब्दे सर्वानुदात्तस्वरः तादृश इवेन समासः इवेन नित्यसमासः पूर्वदप्रतिस्वरत्वं च वक्तव्यम् इत्यनेन पिता इव इत्यर्थे समासः समासे कृते समासस्य इत्यन्तोदात्ते प्राप्ते पूर्वपदस्य प्रकृतिस्वरः तथा च पिता इति शब्दस्य अन्तोदात्तस्वरः तथैव शिष्यते इव शब्दस्य शेषनिघातः तयोः सन्धिवशात् मध्योदात्तस्वरः पितेव इति समस्तः पितेवेति शब्दः मध्योदात्तः शोभनम् उपायनं यस्य इति बहुव्रीहौ नैसुभ्याम् इत्यनेन तदर्थम् एव सूनवे सूनशब्दस्य प्रातिनिधिकत्वात् अन्तोदात्तस्वरः सूनु इति उदात्त उकारस्य स्थाने घेरिङ् इति इत्यनेन गुणे सूनो ए अवादेशे सः अकारः उदात्तः सूनम् ए चतुर्थेकवदनस्य ए प्रत्ययस्य अनुदात्तत्वात् अनुदात्तत्वं तस्य अनुदात्तस्य सुरितः भवति सूनवे। अग्ने इति आमन्त्रितस्य आद्युदात्तः
सूपायनः सूपायनः इत्युक्ते शोभनम् उपायनं यस्य सः सूपायनः यत्र नैशुभ्याम् इति अन्तोदात्तस्वरः भव इति तिङन्तस्य अतिङन्तात् परत्वेन अनुदात्तः इति सचस्वानस्वस्ते इत्यत्र सचस्व इत्युक्ते तिङन्तं तथापि अतिङन्तात् परत्वं नास्ति तिङन्तात् परस्यैव तिङन्तस्य निघातः अतिङन्तात् परत्वं नास्ति इत्यतः न निघातः लसार्वधातुना अनुदात्तस्ति धातुस्वर अवशेषः शतधातुः शप्रत्ययः शप्रत्ययस्य अनुदात्तस्वरः स्व इति लोटः मध्यमपुरुषे एकवचनं तत्र लसार्वधातुकत्वात् अनुदात्तस्वरः धातुस्वरः उदात्तः शिष्यते स च नः इति पूर्ववत् युष्मच्छब्दादेशः अनुदात्तं समोपादादौ बहुवचनस्य वस् नसौ इति सूत्रेण नसादेशः सः अनुदात्तः इति अनुदात्तस्वरः स्वस्तये इत्यत्र स्वस्ति शब्दः कृत्वा अन्तोदात्तः अन्तोदात्तात् स्वस्ति शब्दात् चतुर्थी एकवचने ए प्रत्यये झेर्गिति गुणे अयादेशे अयादेश अकारस्य उदात्तस्थाने जायमानस्य उदात्तस्वरः स्वस्त इति अकारः उदात्तः तत्परस्य एकारस्य उदात्तादनुदात्तस्य स्फुरितः सूत्रेण स्फुरितस्वरो भवति अतः अयम् अग्निः देवेभिः अद्ययमुचि अस्मत् हिताय सततं प्रवर्तमानः देवेषु देवानां देवकर्तृकयागे होतृत्वेन यः अस्ति रत्नादिदानकर्ता तादृशम् अग्निमीडे स च अग्निः तादृशम् अग्निं कुतः ईडे यतः सः देवेभिः ऋषिभिः पूर्वैः नूतनैश्च स्तुत्यः कुतः स्तुत्यः यज्ञे सर्वं प्रतिष्ठितं तादृशः यज्ञः अग्निं विना नोपद्यते स एव अग्निः अस्माभिः यज्ञे दीयमानं द्रव्यम् आहुतिम् इतः तत्र प्रापयति वहति तादृशस्य अग्नेः स्तुत्या वयं किं प्राप्नुमः अग्निना रैमश्नवत्पोषामेव दिवे दीवे यशसं कीरवत्तमम् तादृशस्य अग्नेः प्रसादात् अस्माभिः धनं प्राप्यते तच्च धनं यशोयुक्तं सर्वस्यापि धनेन यशः न भवति चोरोऽपि धनं प्राप्नोति किन्तु धनप्राप्त्या सह यशो न प्राप्नोति किन्तु अग्नेः स्तुत्या अस्माभिः धनं प्राप्यते तच्च यशःप्रदं वीरवत्तमं पुत्रपौत्रादि अभिवृद्धिकरं प्रतिदिनं वर्धमानं दिवे दिवे पोषं यत् प्राप्नोति तादृशं धनम् अग्नेः तादृशं सामर्थ्यं कथमस्ति चेत् यतः सर्वेषां देवानाम् उपकारकः यागेषु चतुर्षु दिक्षुपि अयं हूयते अग्नेय यज्ञमध्वरं विश्वतः परिभूरसि सैद्देवेषु विचित्तः सर्वेषां देवानाम् उपकारकः इति तादृशस्य अग्नेः सामर्थ्यं किं वक्तव्यम् स च अग्निः न केवलम् अभिप्रापणम् इति कार्यं करोति यस्य बहुविधं ज्ञानमस्ति अग्निर्होता कवित्रतिसत्यश्चित्रस्रावस्तमः कविक्रतुः आरब्धः प्रक्रान्तं यत् कर्म तद्विषयकं ज्ञानं तस्य अस्ति एव सः तत्र होता आसीत् देवदत्तयागे
तादृशः अग्निः देवैः सह अस्मद्यागम् आगच्छतु, देवो देवेभिरागमत् यज्ञम् इति सम्प्रार्थ्य द्वितीयवर्गस्थ प्रथममन्त्रेण हे अग्ने अस्माभिः या आहुतिः दीयते तया प्रीतः सन् अस्मभ्यं यत् प्रयच्छति तद् अस्माकमेव हितार्थमिति न तव हिताय भवति। यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि, न केवलम् अस्माकं मङ्गलं तच्चित् तवापि मङ्गलं भवत्येव। तथा सम्पद्विनिमयेन कर्मे पुरस्भवति। दिलीपः दिलीप इन्द्रयोः सम्पद्विनिमयः यथा आसीत् उच्यते, तथैव अग्निः द्रव्यं प्रयच्छति, तद्द्रव्यं वयं पेटिकायां न स्थापयामः, तद्द्रव्यम् आदाय पुनः यागान्तरं पुनः तेन यागेन चित्रितः आहुतिं पुनः अग्निरेव प्राप्नोति। अतः तैः देवेषु गच्छति, पुनः देवेषु गच्छति। तादृशम् अग्निं न केवलं यागादिभिः अस्माभिः एव आहुतिः देयः, यागकाले एव अग्निः स्मर्तव्यः इति न, वयं प्रतिदिनं तदुपासनां कुर्मः। उपत्वाग्ने दिवे दिवे दोषावस्तर्धिया, वयं दिवे दिवे दोषावस्तः धिया बुद्ध्या युक्ताः वयं कीदृशबुद्ध्या प्रणतबुद्ध्या नमो भरन्तः हेमसि तत्समीपम् आगच्छामः। अतः त्वम् अध्वराणां राजन्तं ऋतस्य गोपा ऋतस्य दीदिवीं सत्यफलस्य कर्मफलस्य प्रदातारं रक्षकं स्वगृहे वर्धमानमग्निम् उपैमि वयम्। कुतः यथा पुत्रः पितरं प्रति गच्छति एवमेव वयं त्वामेव पितरं मत्वा तत्समीपम् आगच्छामः। त्वञ्च अस्माकं सोपायनो भव, सुप्रापो भव, अस्मान् सर्वदा रक्ष, पितृवदस्मान् पालय इति प्रार्थना अन्तिमायां रुचि युक्ता। न कश्चित् संशयः अस्ति तत्र वेदानां प्रामाण्यं बहुशः अस्माभिः दृष्टम्। उपोद्घाटग्रन्थे सायणाचार्यैः दृष्टमित्यतः अग्नेः स्तुतिः अत्र प्राधान्येन उच्यते इति। तादृशम् आग्नेयं सूक्तम् अस्माभिः यथामति यथा कालं दृष्टम्। कार्यानुसारं परीक्षाश्च सन्निहिताः सन्ति इति हेतोः कार्यक्रमे किञ्चित् वैलक्षण्यमस्ति इति स्वामिनः ऊचुः। तदनुरोधेन अग्रे कथं कार्यक्रमः इति वयं कालान्तरेण चिन्तयामः। सम्प्रति सोपोद्घातम् आग्ने सूक्तम् अस्माभिः मया च यथावति प्रतिपादितं भवन्तः धीराः भूत्वा अश्रूषुः। तेन वेदज्ञानेन वेदार्थचिन्तनेन अस्मदीयः कालः सुष्ठुगतः। सः वेदपुरुषः विद्यास्वरूपः अस्मान् सर्वदा आनन्दयतु। उतोत्तस्मै तन्वं विशस्रे इति मन्त्रोक्तरीत्या अर्थचिन्तनायां प्रवृत्तानाम् अस्माकं सर्वेषाम् अर्थज्ञानं स्वतः वेदार्थः वेदपुरुषः स्वीयवत्सम् अस्मभ्यं प्रकाशयतु इति सम्प्रार्थ्य अत्र चिन्तनम् उपसंहरामि। यस्य निःश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्।
संस्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।